लब्धुं काव्यरचनां करोति स्म, स्वप्रतिभां दर्शयति स्म। ततः आरभ्य वयं भारतीयाः अपि शोधकर्मणि प्रवृत्तामहे। इदानीं ये छात्राः आधुनिक युगेऽस्मिन् अस्माकं विश्वविद्यालयेषु प्रवेशं लभन्ते, प्रविष्टाः सन्ति, तेषु केचन एव तादृशाः कुशलाः भवन्ति ये सहज बौद्धिक क्षमतया अन्विताः सन्ति। अतः सर्वेष्वपि इमे गुणाः अस्माभिः शिक्षकैः प्रेरणीयाः। ते गुणाः सन्ति। प्रथमः गुणः भवति जिज्ञासा। जिज्ञासायाः समुत्पादनम् अस्माकं शिक्षायाः, अस्माकं शिक्षकाणाम्, अस्माकं विश्वविद्यालयस्य प्रमुखः गुणः स्यात्। एतस्य गुणस्य समुत्पादनं, समभिप्रेरणं, समवलम्बनम् अस्माभिः करणीयमस्ति। अनेन जिज्ञासाकरणेन, जिज्ञासायाः परिरक्षणेन, जिज्ञासायाः अवलम्बनेन अस्माकं शिक्षकाणाम्, अस्मद्द्वारा छात्रं, छात्रशिक्षकाणां द्वारा विश्वविद्यालयस्य प्रतिष्ठा भवितुम्। अतः भो छात्राः, भवन्तः सर्वेपि भाग्यवन्तः। यूनां शिक्षकाणां, प्रशिक्षकाणां मार्गदर्शनं लब्धुं भवन्तः भोपाल परिसरं चितवन्तः। भोपाल परिसरे भवन्तः सन्ति। भोपाल अस्ति नगरं मध्यप्रदेशे अस्ति। शरीरे मध्यप्रदेशस्य सौन्दर्यं, मध्यप्रदेशस्य स्वास्थ्यं यदि भवति तर्हि सम्पूर्ण शरीरस्य उत्तम स्वास्थ्यं भवति। तथैव इदानीं भवन्तः मध्यप्रदेशस्थाः, भोपाल नगरस्थाः, केन्द्रीय संस्कृत विश्वविद्यालयस्थाः सन्ति। तत्तादृशाः भवन्तः इदानीं शोधलेखनम् अपि करिष्यन्ति। शोधप्रबन्धः लिख्यते भवद्भिः, लेखिष्यते। सः लघु भवतु अथवा महान् भवतु, परन्तु अस्ति शोधप्रबन्धः। शोधप्रबन्धः इत्युक्ते यत्किमपि अस्माकम् अज्ञाने अस्ति अथवा यः अस्माभिः न ज्ञायते, अस्माकम् अज्ञातः विषयः अस्ति, तस्य पुनः अस्ति, ज्ञातः अस्ति, परन्तु अल्पज्ञातः अस्ति। सम्यक् वयं पूर्णरूपेण न जानीमहे, अतः अल्पज्ञातः अस्ति। पुनः सन्दिग्धः अपि अस्ति, स्पष्टता नास्ति। तर्हि तादृशविषयस्य, अज्ञातस्य, अल्पज्ञातस्य, पुनः सन्दिग्धस्य च विषयस्य वयं सर्वाङ्गीणम् अध्ययनं यदि कुर्मः, शोधकार्यं कुर्मः, सम्यक् अध्ययन पुरस्सरं तस्य विवेचनं कुर्मः, तर्हि सः अज्ञातः विषयः सुज्ञातः भवति। सः अल्पज्ञातः विषयः पूर्णज्ञातः भवति। अतः सन्दिग्धः विषयः सर्वजनोपयोगी भवितुमर्हति। पश्यतु, इदानीं शोधकार्यमित्युक्ते इदमेव अस्ति। यद् अज्ञातः विषयः अस्ति तस्य सुज्ञातत्वम्, यः विषयः अल्पज्ञातः अस्ति तस्य सुविज्ञातत्वम्, पूर्णज्ञातत्वम्, यः सन्दिग्धः अस्ति तस्य सर्वजनोपयोगित्वम्। एतत्
अपेक्षन्ते। प्रथमः गुणः भवति जिज्ञासा, द्वितीयः गुणः भवति शोधतृष्णा, पिपासा। प्यास लगी तो हम पानी की ओर भागेंगे, पानी को बोतल में लेके हमारे साथ लाते हैं। जब भी प्यास हो जाता है होती है तब पी लेते। यह पिपासा या भवति उपशमनमपि भवति जलपानेन, तथैव शोधतृष्णा अस्माकं छात्राणाम् अस्माकं हृदये सर्वदा शोधतृष्णा स्यात्। भवन्तः शास्त्री आचार्य कक्षा अध्ययन काले इमां तृष्णां न कृतवन्तः स्युः, परन्तु यदा शिक्षा शास्त्रं प्रविष्टवन्तः तर्हि शिक्षा क्षेत्रे इयं तृष्णा महती स्यात्। अतः शोधतृष्णा यदि भवति तर्हि वयं तान् त्रीन् गुणान् प्राप्तुं शक्नुमः। अज्ञातस्य सुज्ञातत्वं, अल्पज्ञातस्य पूर्णज्ञातत्वं, संदिग्धस्य सर्वजनोपयोगित्वम्। एतत्त्रयं लब्धुं प्राप्तुं कारयितुं आरोपयितुं वा अस्माकं जिज्ञासा, अस्माकं शोधतृष्णा, एतदतिरिच्य यशः कामना अपि आवश्यकी। अहं तादृशं प्रबन्धं लिखामि, अनेन प्रबन्धेन मम सर्वत्र जयतु जयतु इति गानं स्यात्, मम प्रशंसनं स्यात्, मम पुरस्कारः स्यात्, मम प्रबन्धः प्रकाशितः स्यात्, पुस्तकरूपेण सर्वत्र मम प्रबन्धः विराजेत। अतः तादृशी यदि यशः कामना भवति तर्हि वयं शोधकार्यं सम्यक् कर्तुं शक्नुमः। जिज्ञासा यदि प्रथमगुणः भवति तर्हि भाषां सम्यक् अधिगन्तुं शक्नुमः। भाषायां प्रभुत्वं भवति चेत् वयं लेखने प्रभुत्वं प्राप्नुमः। भवन्तः संस्कृतेन लेखिष्यन्ति। अस्य विश्वविद्यालयस्य इदं प्रतिष्ठात्मकं कर्म अस्ति। अन्येषु प्रायः विश्वविद्यालयेषु शोधप्रबन्धः आङ्ग्लभाषया हिंदी भाषया वा लिख्यते, संस्कृत उपाधिमपि लभ्यते। परन्तु अस्माकं विश्वविद्यालयस्य इदं प्रतिष्ठात्मकं कार्यमस्ति। वयं संस्कृतेन पठामः, संस्कृतेन लिखामः, संस्कृतेनैव चर्चां कुर्मः। अतः तादृशी जिज्ञासा भवत्सु स्यात्। तया जिज्ञासया एव वयं भाषायाम् अधिकारं प्राप्तुं शक्नुमः। भाषायाम् अधिकारः यावान् भवति तावता अधिकारेण वयं लेखने क्षमाः भवामः। लेखनं यदि सम्यक् सुष्ठु भवति तर्हि अस्माकं प्रबन्धः सर्वत्र जेगीयते। अतः भवतां कृते वाक्यरचना आरभ्य इदानीं भवन्तः सरल संस्कृतम् इति शृण्वन्ति, प्रौढ संस्कृतम् इत्यपि शृण्वन्ति। तर्हि प्रकारद्वयेस्मिन् सरल प्रौढम् इति रूपद्वयमपि भवतां लेखने स्यात्। सरलया लेखितुं प्रौढया लेखितुमपि भवतां क्षमता स्यात्। तदर्थं जिज्ञासा, तदर्थम् अस्माकं तृष्णा, तदर्थम् अस्माकं उद्यमः, तदर्थम् अस्माकं मार्गदर्शनं, तदर्थम् अस्माकं स्वाध्यायः, तदर्थम् अस्माकम् अभ्यासः। एतैरेव सोपानैः वयं सुलेखं कर्तुं शक्नुमः। भवन्तः किमपि कुर्वन्तु, अन्यथा एतत् न भवितुमर्हति। अतः आकांक्षा पूर्तये भवतां या आकांक्षा भवति तस्याः आकांक्षायाः सम्पूर्तये यशस्ते शोधतृष्णोपशमनाय शोधपत्रलेखनम् आवश्यकम्। इदानीं शोधपत्रं शोधप्रबन्धः इति उच्यते। को भेदः अनयोर्मध्ये? शोधप्रबन्धः भवति सुमहान् विख्यातस्य विषय विशेषज्ञस्य मार्गदर्शकस्य मार्गदर्शने भवन्तः
कार्यं कुर्वन्ति तथा कृत्वा सः विशेषज्ञः मार्गदर्शकः स्वकीय प्रतिभां भवद्वारा लोकं प्रति दर्शयति भवद्वारा तत्कार्यं कृत्वा लोकाय समर्पयति पश्चात् भवति पुरतः भवान् भवति अतः भवतः तत्र स्वातन्त्र्यं मध्यमम् अस्ति पूर्णरूपेण नास्ति विषय विशेषज्ञस्य छाया भवति अतः शोधप्रबन्धः तथा केचन शिष्यादिच्छेद पराजय इति भावनया बहु शिष्यं स्वतन्त्रं कृत्वा अग्रे अग्रे मार्गदर्शनं पश्चात् पृष्ठभूमौ कुर्वन्तः अग्रे अग्रे छात्रान् प्रेरयन्ति तादृशाः अत्यन्तं विरलाः विषयविशेषज्ञाः भवन्ति केचन विषयविशेषज्ञाः केवलं प्राक्तनशोधप्रबन्धान् दृष्ट्वा तदनुगुणं विषयं यच्छन्ति छात्राः अपि तस्य अनुगुणमेव कार्यं कुर्वन्ति स्वकीय इच्छा स्वकीय जिज्ञासा स्वकीय आकांक्षा किमपि तत्र न कार्यं करिष्यति तदस्ति उस प्रबंध को देखो आप देख लो आप ऐसे ही लिख लो वहां ये जनपद है इसके जनपद को बदल दो दूसरा जनपद लिखो अलग सा जातं वर्षत्रये सा प्रबन्धः पूर्णः भवति अनेन प्रबन्धेन किमपि प्रयोजनं न सिद्ध्यति भवन्तः शोधच्छात्राः इति वक्तुं यदि अर्हन्ति तर्हि शोधच्छात्राणाम् अर्हता तदा भवति यदा स्वयं जिज्ञासा भवति स्वयं शोधतृष्णा भवति स्वयं समस्या चेत् आतुरता आतुरता इत्युक्ते तड़पना मुझे ये विषय लेना है इस विषय में मुझे करना है इस विषय में मुझे अलग आपन दिखाना है इस विषय में जो पूर्वजों ने किया है उसके हट के मैं कुछ नया तत्व को प्रकाशित करूंगा करना चाहता हूं करना चाहती हूं ये जो जिज्ञासा है ये जो तृष्णा है यही आपको शोध प्रबंध के ओर ले जाए शोध लेख में आपकी स्वतंत्रता रहेगी अन्यथा विषय विशेषज्ञस्य मार्गदर्शकस्य नाम एव भवति यदि सः प्रबन्धः सर्वैः जेगीयते तर्हि शोध प्रबन्धस्य निदेशकः प्रख्यातः भवति यदि शोध प्रबन्धः दृढीक्रियते तर्हि शोध प्रबन्धस्य निदेशकः छात्रं निन्दति मेरी बात आपने नहीं सुना मेरे जैसा आपने नहीं किया आपकी किए हुए इस कारण मेरे बदनाम हो रही है एवं शिक्षकः तदा छात्रमेव जितति अतः छात्रस्य स्वातन्त्र्यम् आवश्यकं छात्रस्य स्वयं चिन्तनम् आवश्यकं छात्रस्य स्वयं जिज्ञासा आवश्यकी छात्रस्य स्वयं तत्र लीनता आवश्यकी तल्लीनता अतः शोधच्छात्रस्य शिक्षाचार्य कक्षायां लघु शोध प्रबन्धस्य प्रारूपम् अस्माभिः शिक्ष्यते लघु शोध प्रबन्ध माध्यमेन बृहतः शोध प्रबन्धस्य लेखनाय काचित् सरणिः अस्माभिः प्रदर्श्यते अस्माभिः दर्श्यते अस्माभिः बोध्यते अस्माभिः प्रचोद्यते तद्वारा भवन्तः जिज्ञासावन्तः स्युः स्वयं समस्यां जेतुम् अर्हाः स्युः तर्हि समस्या इति उच्यते किम् इत्युक्ते अस्माकं भारतीय सम्प्रदाये भारतीय परम्परायां समस्या काचिदपि नास्ति वयम् आङ्ग्लभाषायाः पदस्य अनुवादं कुर्मः अनुवादे जीवनं यापयामः प्राब्लम् इति अस्ति आङ्ग्लभाषायां तस्य प्रॉब्लम इत्यस्य समस्या इति वयं अनुवादं कृतवन्तः अतः इदानीं कोई प्रॉब्लम ले लो उसका सॉल्व कर इसी प्रॉब्लम को लेकर सॉल्व करना ही रिसर्च है इति एकः वादः अपि प्रचलति तर्हि समस्या भवति समाधानार्थम् एकः प्रस्तावितः प्रश्नः भवन्तः एकवारम् एतद् लिखन्तु समस्या इत्युक्ते का इत्युक्ते समस्या भवति
समाधानार्थम् एकः प्रस्तावितः प्रश्नः। तस्य प्रश्नस्य उत्तरान्वेषणमेव शोधः। सः प्रश्नः अतीव सुदीर्घः प्रश्नः, प्रस्तावितः प्रश्नः। कः प्रस्तावितः प्रश्नः? समाधानार्थं प्रस्तावितः एकः प्रश्नः। A problem is question proposed for solution. अतः तादृश प्रश्नस्य उत्तरान्वेषणं समाधानान्वेषणम् एव शोधकर्तुः कार्यम्। अतः इदानीं प्रश्नः कः? तस्य प्रश्नस्य उत्तरं किम्? अस्माकं भारतीय परम्परायां विषयः एव आसीत्। विषयः स्वीकरणीयः, तस्य विषयस्य अस्माभिः समाधानम् अथवा तस्य विषयस्य यः अज्ञातः अंशः अस्ति, यः अल्पज्ञातः अंशः अस्ति, बहुभिः न ज्ञायते, तादृशस्य अज्ञातस्य अल्पज्ञातस्य संदिग्धस्य अंशस्य अंशानां वा सर्वजनोपयोगित्वकरणमेव शोधलेखनं, शोधप्रबन्धः। एकस्य बृहतः शोधप्रबन्धस्य बहूनि शोधपत्राणि भवितुमर्हन्ति। अयमेव अत्र भेदः अस्ति। शोधपत्रं, शोधप्रबन्धः, अनयोः मध्ये को भेदः? शोधप्रबन्धः महाकायः, शोधपत्रम् अल्पकायः। परन्तु एकस्यैव शोधविषयस्य, शोधप्रबन्धस्य यः विषयः अस्ति, तस्य शोधविषयस्य बहुशः खण्डशः भागशः वयं शोधपत्रं लेखितुं शक्नुमः। इदानीं भवन्तः साहित्यम् अधीत्य आगतवन्तः, व्याकरणम् अधीत्य आगतवन्तः, दर्शनम् अधीत्य आगतवन्तः। तर्हि दर्शनं वयं स्वीकुर्मः। भारतीय दर्शनानि इति एकं समीक्षात्मकम् अध्ययनम् इति एकं विषयं स्वीकृत्य शोधप्रबन्धः लिखितः केनचित्। तर्हि तस्यैव शोधप्रबन्धस्य यत् शीर्षकमस्ति भारतीय दर्शनानां समीक्षात्मकम् अध्ययनम् इति, तत्रैव भवान् शोधपत्रं लेखितुं शक्नोति, बहूनि शोधपत्राणि लेखितुं शक्नोति। भारतीय दर्शनं किम् इति एकं शोधपत्रम्। पुनः आस्तिक दर्शनानि कानि एकं शोधपत्रम्। पुनः नास्तिक दर्शनानि कानि एकं शोधपत्रम्। पुनः आस्तिक दर्शनेषु चार्वाक दर्शनस्य खण्डन रीतिः का एकं शोधपत्रम्। एवं भवान् बहूनि शोधपत्राणि लेखितुं प्रभवति। अतः शोधपत्र लेखने छात्रः स्वतन्त्रः भवति। छात्रस्य अध्ययन क्षमता कारणं भवति, छात्रस्य इच्छा कारणं भवति, छात्रस्य स्वाध्याय बलं कारणं भवति। यथेच्छति तथा कर्तुं शक्नोति। परन्तु शोधप्रबन्धे मार्गदर्शकस्य परिश्रमः, मार्गदर्शकस्य निर्देशः, मार्गदर्शकस्य परिपालनम् आवश्यकमस्ति। तदानीं छात्रः स्वतन्त्रः नास्ति, द्वाभ्यां गन्तव्यम्। भवन्तः श्रुतवन्तः स्युः, अनेक विश्वविद्यालयों में छात्र, शोध छात्र और मार्गदर्शकों के बीच में संबंध न अच्छा होने के कारण प्रबंध बहुत विलंबित हो जाता है। कभी कभी अत्यंत सेवा करने से, घर की सेवा करने से लिखित प्रबंध भी मिल जाता है। इसके कारण क्या होता है? सिर्फ प्रमाण पत्र लाभ। अन्यथा छात्रस्य बुद्धिः, छात्रस्य प्रतिभा, छात्रस्य बौद्धिक क्षमता, छात्रस्य जिज्ञासा बलं, छात्रस्य तृष्णा, एतत् सर्वं तत्र न भवति। अतः भवताम् इच्छायाः अनुगुणं भवन्तः कमपि विषयं स्वीकृत्य लेखनम् इच्छन्ति तर्हि शोधलेखान् आरभन्ताम्। बहुविधान् शोधलेखान् आरभन्ताम्। भवतां पाठ्यक्रमे मनोविज्ञानमस्ति, तर्हि शिक्षाशास्त्र कक्षायां यत् मनोविज्ञानमस्ति,
शिक्षाचार्यकक्षायां यद् मनोविज्ञानमस्ति तस्य तस्य मनोविज्ञानपाठ्यक्रमस्य एकैकाम् अन्वितिं स्वीकृत्य एकं शोधलेखम् आरभन्तः। तर्हि पश्यतु, शोधलेखाः कति भवितुमर्हन्ति। एकस्यामेव अन्वितौ एकं बिन्दुं स्वीकृत्य भवन्तः शोधपत्रं लिखन्तु। पृष्ठद्वयात्मकं लिखन्तु, पञ्चपृष्ठात्मकं लिखन्तु, 8 पृष्ठानि लिखन्तु अथवा 20 पृष्ठानि लिखन्तु, भवतां क्षमता अस्ति। तदर्थं लैब्ररी गच्छतु, तदर्थं भवतां शिक्षाशास्त्रिकक्षायाः अनुभवं स्मरन्तु, ज्ञानं स्मरन्तु, तदनुगुणं पुस्तकानि अन्विष्य पुस्तकानां परिशीलनं विधाय भवतां भाषा या अस्ति तत्र अधिकारं सम्पाद्य तया भाषया सरलया स्पष्टया सहजतया भवन्तः लेखितुम् आरभन्ताम्। तर्हि शोधलेखाः बहवः भविष्यन्ति। अहं ज्ञातुम् इच्छामि, शिक्षाचार्यकक्षायां तृतीयसत्रार्थे कति सन्ति? 6 छात्राः। आम् आचार्य। तर्हि 6 छात्राः यदि सम्भूय एकैकः अपि छात्रः मनोविज्ञानपत्रं स्वीकृत्य शोधलेखं लिखति चेत् 6 पत्राणि भवन्ति। पुनः दर्शनं स्वीकृत्य लिखति चेत् तत्रापि 6 पत्राणि भवन्ति। एवं भवन्तः अस्मिन् सत्रार्थे अथवा अस्मिन् सत्रार्थे कालः गतः चेत् चतुर्थसत्रार्थे भवन्तः शोधपत्राणि लिखन्तु शिक्षायाः क्षेत्रम्। अतः शिक्षाक्षेत्रे विद्यमानाः समस्याः परिहर्तुं अनुसन्धानं प्रवर्तताम्। शैक्षिकसमस्यानां परिपूर्णावबोधः। भवन्तः, अहं मन्दमेव वदामि, शैक्षिकसमस्यानां परिपूर्णावबोधः परिहारश्च शैक्षिक अनुसन्धानम् अन्तरेण न सम्भवति। एतदस्माभिः स्फुटं ज्ञातव्यम्। शैक्षिक अनुसन्धानेन विना सः परिहारः कथमपि न सम्भवति। कः परिहारः? शैक्षिकसमस्यानां परिहारः, समाधानम् अथवा परिपूर्ण अवबोधः। परिपूर्णतया सम्यक् अवबोधः तस्याः समस्यायाः शैक्षिक अनुसन्धानं विना न सम्भवति। अतः शिक्षाक्षेत्रे अनुभूयमान समस्यानां समाधानाय वैज्ञानिकरीत्या व्यवस्थित अनुसन्धानपद्धत्या च कृतं कार्यं शिक्षानुसन्धानमिति वयं वदामः। अतः एतस्य अनुसन्धानस्य कृते अस्माभिः बहु किञ्चित् चिन्तनीयमस्ति। भवन्तः लघुशोधप्रबन्धं लेखिष्यन्ति अथवा इदानीम् आरब्धवन्तः स्युः। अग्रिमसत्रार्थे तत् प्रपूरणीयमस्ति। तदर्थं भवद्भिः किं करणीयं? स्वजिज्ञासार्थम् अहं वदन्नस्मि। भवन्तः सम्बद्धसाहित्यम् इति यदस्ति तद् भवन्तः अनन्तरं करिष्यन्ति, परन्तु इदानीमेव कुर्वन्तु। विषयचयनं यदि भवति तर्हि विषयचयनस्य आधारेण भवन्तः सम्बद्धसाहित्यम् एकं विषयम् आश्रित्य पूर्वछात्राः, शोधछात्राः अथवा अस्माकम् अग्रजाः अथवा अन्य विश्वविद्यालयीय छात्राः, शोधछात्राः अस्मिन् विषये कीदृशं शोधकार्यम् अकुर्वन्, तर्हि तेषां प्रबन्धान् भवन्तः अवलोकयन्तु। यावतः अधिकान् शोधप्रबन्धान् भवन्तः परिशीलयन्ति तर्हि भवतां कृते मस्तिष्कं कार्यं करोति, अवबोधः सम्यक् भवति, बोधसत्त्वं सम्यक् भवति। तर्हि नूतनसमस्यायाः चयनं कथं किमर्थमिति बोधः भवति।
अतः नूतन समस्यायाः चयनं कथं किमर्थम् एतदर्थं किम् आवश्यकं सम्बद्धसाहित्यस्य अध्ययनम् आवश्यकम्। इदानीं भवन्तः संस्कृतभाषाविषये शोधं कर्तुम् इच्छन्ति चिन्तयन्तु, तर्हि संस्कृतभाषाम् अधिकृत्य भाषायाः विषये यानि अनुसन्धानानि पूर्वं जातानि सन्ति अथवा यानि पुस्तकानि लभ्यन्ते अथवा ये शोधलेखाः पत्रपत्रिकासु उपलभ्यन्ते तेषां च चयनं विधाय परिशीलनं करणीयम्। अनन्तरमेव स्वविषयस्य विषये चयनस्य शीर्षकं निर्धारणीयम्। नूतनसमस्यायाः चयनं करणीयमस्ति। द्वितीयमस्ति अनुसन्धानस्य कार्यक्षेत्रं कीदृशम् अस्ति इति अस्माभिः अवलोकनीयमस्ति। पुनः चितसमस्यायै या समस्या चिता तस्यै समस्यायै कः विधिः प्रयुक्तः उपयुक्तः इति अस्माभिः विषये अस्माभिः अनुसन्धानं करणीयम्। अनुसन्धानम् इत्युक्ते ग्रन्थपरिशीलनं करणीयमस्ति, सम्बद्धसाहित्यं परिशीलनीयमस्ति, उपकरणानि कानि भवितुमर्हन्ति, कानि कुतः प्राप्यन्ते उपकरणानि, कथं प्राप्तव्यानि उपकरणानि, कीदृशानि उपकरणानि अस्माभिः चेतव्यानि इति तद्विषये अस्माभिः चिन्तनं करणीयम्। पुनः समस्यायाः परिभाषीकरणं कथं पूर्वजाः स्वस्वविषयस्य समस्यायाः परिभाषीकरणं कथम् अकुर्वन्, तत्र कः तर्कः, कः मार्गः, कः उपायः इति तद् अन्वेषणम् अस्माभिः करणीयमस्ति। समस्यायाः परिभाषीकरणं, पुनः अवधारणा, समस्यायाः अवधारणा अस्माभिः करणीया। समस्यायाः सीमाङ्कनं कथं करणीयम्, समस्यायाः प्राक्कल्पना कथं निर्णेया, एतद् विषये अस्माभिः अध्ययनं करणीयमस्ति। तस्य अध्ययनं करणीयं सम्बद्धसाहित्यस्य अध्ययनं करणीयम्, बहूनां ग्रन्थानां परिशीलनं करणीयम्। एतत् यत् मया उच्यमानमस्ति बहूनां छात्राणां कदाचित् न रोचेत। किमर्थम्? आप तो इतना लंबा चौड़ा बोल रहे हो, इसमें हमने 6 महीने में क्या करें? परंतु भवद्भिः करणीयम्। ग्रन्थद्वयं वा परिशीलयन्तु, लेखद्वयं वा परिशीलयन्तु, कानिचन पुस्तकानि परिशीलयन्तु, तदनन्तरमेव स्वकीयसमस्यायाः विषये लेखनम् आरभताम्। अन्यथा भवतां लघुशोधप्रबन्धः भवतु, शोधप्रबन्धः भवतु अथवा शोधपत्रं भवतु, परिपूर्णरूपेण शोभां न प्राप्नोति। यदि शोभा प्राप्तव्या तर्हि भवद्भिः अयं श्रमः करणीयः। अहं यः अपि उक्तवान् आसम्, बहु परिश्रमः एव कौशलम् अस्ति। परिश्रमेण विना कौशलस्य प्राप्तिः न भवति। अतः कृपया भवन्तः तद्विषये मतिं कुर्वन्तु। अहं किञ्चित् एतान्येव वाक्यानि भवतां कृते संस्मरणाय लिखामि। भवन्तः एतस्य विषये भवन्तः पुनः पुनः चिन्तयन्तु, तर्हि भवतां कृते लाभाय भविष्यति। अहं किञ्चित् अत्र मम ट्याब् अस्ति, ट्याब् द्वारा लिखन् अस्ति, किञ्चित् शेर् करोमि भवतां कृते। किमपि दृश्यते भवतां? आम् आचार्य। जालिका दृश्यते। अहं किम् अत्र उक्तवान्? प्रथमम् अस्माभिः समस्या का दृश्यते? समस्या भवति
समाधानार्थम प्रस्तावितः एतद् भवन्तः पुनः पुनः चिन्तयन्तु। समाधानार्थम एकः प्रस्तावितः प्रश्नः। तस्य लेखनी भवति। समस्या और कोई नहीं है, समाधान के लिए प्रस्तावित प्रश्न है। अतः समस्या का इति अस्माभिः समस्यायाः चयन अस्माभिः करणीयम्। अतः नूतन समस्यायाः चयनं कथम् किमर्थम् एतत् भवद्भिः चिन्तनीयम्। का आवश्यकता अस्ति? किमर्थम् इत्युक्ते तैव पुनः अहं स्पष्टं करोमि। का आवश्यकता अस्ति? क्या जरूरत है नूतन समस्या का? परन्तु भवन्तः इदानीं शोधकार्यं कर्तुम् अत्र उपस्थिताः लघुशोधप्रबन्धं लेखिष्यन्ति। तर्हि लघुशोधप्रबन्धस्यापि काचित् समस्या स्यात्, इत्युक्ते कश्चन विषयः स्यात्। तर्हि तस्याः समस्यायाः चयनं कथं, किमर्थम्, अथवा समस्यायाः का आवश्यकता अस्ति इति एतस्य प्रश्नस्य उत्तरम् अन्वेषणीयम्। यदि भवन्तः उत्तरं वक्तुम्, उत्तरं स्पष्टतया लेखितुं समर्थाः भवन्ति तर्हि चयनं जातम्, चयनं सुकरं भविष्यति। चयनं किं भविष्यति? सुकरं भविष्यति। अहं तत्र अन्यवर्णेन लिखामि, सुकरं भविष्यति। कदा सुकरं भविष्यति? यदा भवन्तः कथं, किमर्थं, का आवश्यकता इति प्रश्नानाम् उत्तरं दातुं समर्थाः भवन्ति तर्हि भवतां समस्या सुकरं भविष्यति, चयनं सुकरं भविष्यति। अग्रे अस्ति अनुसन्धानस्य कार्यक्षेत्रम्। अनुसन्धानस्य, कस्य अनुसन्धानस्य? भवतां शिक्षाक्षेत्रे अनुसन्धानस्य कार्यक्षेत्रं कीदृशं? प्रश्नः कीदृशम्? एतस्य उत्तरं भवद्भिः अन्वेषणीयं, प्राप्तव्यम्। अहं पृच्छामि, भवद्भिः वक्तव्यं। भवतः गुरुः पृच्छति, वक्तव्यं। भवतां शिष्य सहपाठी पृच्छति, अनुसन्धानस्य कार्यक्षेत्रं कीदृशमस्ति, तर्हि उत्तरं दातुं सामर्थ्यं स्यात्। उत्तरं लिखितरूपेण अभिव्यक्तीकर्तुं सामर्थ्यं स्यात्। यदा एतस्य प्रश्नस्य उत्तरं लभ्यते तर्हि भवताम् अनुसन्धानस्य कार्यक्षेत्रं स्पष्टं भवति, स्पष्टं भवति। एतदस्ति उत्तरम्। पुनः चित्तसमस्यायै कः विधिः उपयुक्तः? चित्तसमस्या, भवद्भिः या समस्या चिता, अस्याः समस्यायाः चित्तसमस्यायै कः विधिः उपयुक्तः? कः विधिः उपयुक्तः इति प्रश्नः अस्माभिः करणीयः। जुड़ जाओ लिंक में आप। प्रश्न करणं सरलं, परन्तु तस्य उत्तरान्वेषणं मैं भेजता हूँ, हम मेरे द्वारा जो चयन किया है समस्या की करणं कथम्? किं तत्र भवति? पुनः अवधारणा, समस्यायाः अवधारणा का? अवधारणा इत्युक्ते कान्सेप्ट्, सप्रत्ययः। समस्यायाः सप्रत्ययः कथं स्यात्, किं स्यात्? कान्सेप्ट् यदि स्पष्टं भवति तर्हि भवन्तः शोधकार्यं सम्यक् कर्तुं शक्नुवन्ति। पुनः सीमाङ्कनं, समस्या स्वीकृता परन्तु तस्य वैपुल्यमस्ति, तर्हि सुदीर्घता अस्ति, व्यापकमस्ति, तर्हि किं करणीयं? तस्य सीमाङ्कनं कथं करणीयं, केन प्रकारेण सीमाङ्कनं भवितुमर्हति। पुनः प्राक्कल्पना, प्राक्कल्पना निर्माण रचना,
कल्पना कथम् इति एतादृश प्रश्नानाम् उत्तराणि प्राप्तुं सम्बद्धसाहित्यस्य अध्ययनं करणीयम्। सम्बद्धसाहित्यम् अथवा ग्रन्थानां परिशीलनम् अथवा शोधलेखानां पठनम्। इदानीं किं जायमानमस्ति, सम्बद्धसाहित्य को देखा, वैसे ही वैसा कॉपी पेस्ट कर दिया, ग्रंथों को परिशीलन से मजाक से ले लिया, उसको वैसे ही ले लिया, शोध लेख को वैसे ही ले लिया। नहीं, ये नहीं करना। पढ़ो, पठतु सम्यक्, पठित्वा भवान् किं कर्तुं शक्नोति, तत्र नावीन्यं किम् आनेतुं शक्नोति, वैशिष्ट्यं किम् आनेतुं शक्नोति, वैचित्र्यं किं प्रतिपादयितुं शक्नोति, एतत् चिन्तनं भवतः स्वातन्त्र्यं कल्पयति। तस्मात् विनूतनं विषयं प्राप्तुं दर्शयितुं भवान् प्रभवति। अतः भवतः एतत् सर्वम् आवश्यकमस्ति इति अहं तत् इदानीं यावदेव। इमानि वाक्यकणिकानि ब्रह्मसूत्रवाक्यानि न सन्ति, परन्तु अतीषां वाक्यानां भवान् किञ्चित् परिशीलनं करोतु, चिन्तयतु, मनसि चिन्तयतु, तर्हि भवतः सर्वस्यापि उत्तरं प्राप्तुं शक्यते। तर्हि उत्तरं यदि प्राप्नोति तर्हि भवान् शोधकार्यात् प्रवृत्तः। अस्माकम् इदमेव लक्ष्यं स्यात्, यः अज्ञातः विषयः मम अथवा अन्येषामस्ति, यः अल्पज्ञातः विषयः अस्ति मम अथवा अन्येषां, यः संदिग्धः विषयः अस्ति मम अथवा अन्येषां, तस्य अज्ञातस्य अल्पज्ञातस्य संदिग्धस्य विषयस्य सुज्ञातत्वं प्रपूर्णज्ञातत्वं सर्वजनोपयोगित्वं च सम्पादनम् एव शोधप्रबन्धलेखनम् अथवा शोधपत्रलेखनम्। शोधपत्रलेखनम् अत्यन्तं स्वतन्त्रं भवति, भवतः प्रतिभायाः आश्रित्य। शोधप्रबन्धः स्वतन्त्रः अपि भवति, पराधीनः अपि। पराधीनः इत्युक्ते भवतः विषय विशेषज्ञरूपेण यः मार्गदर्शकः अस्ति, तस्य मार्गदर्शकस्यापि परिपूर्णसहयोगः अपेक्षते। यदि तस्य चिन्तनानुगुणं प्रबन्धः न प्रवर्तते तर्हि अपि कष्टम्। यदि भवतः चिन्तनानुगुणमपि न प्रवर्तते तर्हि अपि कष्टम्। अतः द्वयोरपि चिन्तनयोः सम्मेलनं, सहयोगः, अवलम्बनं यदि भवति तर्हि शोधप्रबन्धः सुष्ठुः भवति। अतः भवन्तः सर्वेपि शोधलेखनाय प्रथमं भाषायाम् अधिकारं लभन्ताम्। भाषायाम् इत्युक्ते प्रथमं सरलानि वाक्यानि लेखितुं समर्थाः स्युः। प्रौढानि